നമസ്തേ പ്രിയ പ്രേക്ഷകാः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी केरळराज्ये प्रलयावस्थां निवारयितुम् भारतं मातृकारूपेण वर्तमानां दुरन्तनिवारणपद्धतिम् आविष्करोति इति केरळमुख्यमन्त्री श्री वि डि सतीशन् महोदयः जलसंभरणीनां प्रवर्तनानि सक्रियरूपेण शास्त्रीयरूपेण च प्रावर्तयितुं कृतकबुद्धि अधिष्ठित प्रबन्धक संविधानं प्राबल्ये वर्तिष्यति। वर्षसाध्यता नदीकूलस्य जलस्थितिः वृष्टिदेशे वर्षमापनं जलसंभरण्यां जलप्रवाहस्य गमनागमनम् इत्यादयः एकीकृत्य एव प्रवर्तयेत् इति सः प्रास्थौत्। जलसंभरणीषु निक्षिप्तानि मालिन्यानि मलानि सिगदानि च निर्मार्जयेयुः। एतदर्थं जलराजस्वविभागौ परस्परं सम्बन्ध्य प्रवर्तने करिष्यतः। यदि क्रियते तर्हि जलोपप्लवसाध्यता च 6% विरोद्धुं च शक्यते। वर्षकालात् परम् एतदर्थं यत्नं करिष्यतीति च सः प्रस्तौति स्म। तमिळ्नाडुराज्ये आयव्ययपत्रकविज्ञापनद्वारा विवाहे सन्नद्धयुवतीनां 8 ग्रां सुवर्णनाणयं पट्टाम्बरं च सर्वकारः सम्मानरूपेण दास्यति। सर्वकार सार्वजनीन आतुरालये लब्धजन्मनां बालिकानाम् 1 ग्रां सुवर्णनाणयमपि लभ्येत। निर्वाचनवेलायां विजयमहोदयस्य TVK दलस्य प्रकटनपत्रिकायामेव जनहितार्थं जनप्रियवाग्दानानि दत्तवन्तानि आसन्। विधवानाम् अनाथानां क्लीबानां भिन्नशेषिजनानां च साहाय्यमाचरितुं 100% निःशुल्करूपेण 5 अजानां दानानि 10,000 स्त्रीणां क्षेमार्थं क्षीरगवां च दानम् आयव्ययपत्रके अस्ति। धन्यवादः।